मौनं व्याख्या प्रकटितपरब्रह्मतत्त्वं युवानं वर्षेष्ठान्तेवसदृशीर्घनैर्हि आवृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलित चिन्मुद्रमानन्दमूर्तिं स्वात्मा राममुदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निशन्नं, सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्चेदक्षं नमामि चित्रं वटतरोर्मूले वृद्धा शिष्या गुरोर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु निदये सर्ववेद्यानां विषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः ओ शान्ति शान्ति शान्तिः विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा नेत्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये बीजस्यां तरि वा गुरोजगदितं प्राणिर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्रचित्रीकृतम् मायावीव विजृम्बयत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात्तत्त्वमसीतिवेदवचसा यो भोतयत्याश्रितान् यस्साक्षात्करणाद्भवेन्न पुरणा वृत्तिर्भवाम्बो तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये नानाच्छिद्रघटोदरस्ति तमः ज्ञानं यस्य तु चक्षुराधिकरणाद्वारा बहिःस्पन्दते जानामीति तमेव बान्तमनुब्येतस्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः स्त्रीपालां द जडोपमात्स्वहमिति भ्रान्तावृशं वादिनः मायाशक्तिविलासकल्पितमः व्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादनात् सन्मात्रः करणोपसंहरणतो यो बूत् पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तस्फुरन्तं सदा स्वात्मानां प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्राध्यात्मना भेदतः स्वप्ने जाग्रति वाय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये भूरम्भांस्य नलोम् नातो हिमान्शुः पुमान् इत्याभातिचराचरात्मकमिदं यस्यैव मूर्त्याष्टकम् नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्माद्विभो तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्माधमुष्मिंस्तवे तेना स्वाश्रयवनात्तदर्थमनना ध्यानाच्च सङ्कीर्तनात् सर्वात्मत्वमिति स्फुटीकृतमिदं यस्माधमुष्मिंस्तवे तेना स्वाश्रवनात्तधर्तमननात् ध्यानाच्च सङ्कीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येत्तत्पुनरष्टदा परिणतं चैश्वर्यमव्याहतम् इति श्रीमशङ्कराचार्यविरचित दक्षिणामूर्तिस्तोत्रं सम्पूर्णम् ఈ దక్షిణామూర్తి స్తోత్రం బుద్ధిని ఆరోగ్యాన్ని జ్ఞానాన్ని మేధాశక్తిని ప్రసాదిస్తుంది